अथ द्वितीयोऽध्यायः। श्रीशुक उवाच प्रलम्बपकचाणूरतृणावर्तमहाशनैः मुष्टिकारिष्टद्विविधपूतना केशिधेनुकैः अन्यैश्चासुरभूपालैः बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलीमागधसंश्रयः ते पीडितानि विविशुः कुरु पञ्चालकेकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कोसलानपि एके तमनुरुन्धानाज्ञातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या उग्रसेनिना सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः भगवानपि विश्वात्मा विदित्वा कंसजम्भयम् यदूनां निजनाथानां योगमायां समादिशत् गच्छते विप्रजं भद्रे गोपगोपीरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंससंविज्ञा विवरेषु वसन्तिः देवक्या जठरे गर्भं शेषाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्याबुदरे सन्निवेशया अथाहमांशभागेन देवक्याः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि अर्चिष्यन्ति मनुष्यस्त्वां सर्वकामपरेश्वरीं धूपोपहारबलिः सर्वकामवरप्रदां नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च माया नारायणी शानी शारदेत्यम्बिकेति च गर्भसंकर्षणात्तं वै प्राहुः संकर्षणं भुवि रामेति लोकरमणात् बलं बलभद्रुत्रयात् सन्दिष्वैवं भगवता ततेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गाङ्गता तत्तथा करोत् गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विस्रंसितो गर्भाः इति पौरा विचक्रुषुः भगवानपि विश्वात्मा भक्तानां भवजङ्करः आविवेशांशभागेन मन आनकदुन्दुभेः स बिभ्रत् पौरुषं धाम विराजमानो यथारविः दुरासदोति दुर्दर्शो भूतानां सम्बभूवः ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी ददार सर्वात्मकमात्मभूतं काष्ठाजतान्दितानन्दकरं मनस्तः सा देवकी सर्वजगन्निवास निवासभूता नितरान्नरेजे भोगेन्द्रगेहे कृषिकेवरुद्धा सरस्वती ज्ञानकले यथा सती तां वीक्षकं सः प्रभयाजितन्तरा विरोचयन्तीं भवनं शुचिस्मिताम् आहिष मे प्राणहरो हरिर्गुहा ध्रुवं श्रितो यन्नपुरे जमीदृशि किमद्य तस्मिन् करणीयमाशु मे यदर्थतन्त्रो न विहन्ति विक्रमम् स्त्रियाः स्वसुर्गुरुमत्यावधोजं यशश्रियं हन्त्यनुकूलमायुः स एष जीवन् खलु संभरेतो वर्तेत योऽत्यन्तप्रशंसितेन देहे मृते तम् मनुजाः गन्ता तमोन्धं तनुमानिनो ध्रुवम् इति घोरतरात् भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षंस्तज्जन्मा हरेर्वैरानुबन्धकृत् आसीनः संविशंस्तिष्ठन् भुञ्जानः पर्यटन् महीं चिन्तयानो हृषीकेशम् अपश्यत्तन्मयं जगत् ब्रह्मा भवश्च तत्रैत्यमुनिभिर्नारदादिभिः देवैः सानुचरैः साकङ्गीर्भिर्वृषणमैडयन् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं च सत्यं वृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकाजनोऽसौ द्विपलस्त्रिमूलश्चतुरसः पञ्चविधः षडात्मा सप्तत्वकष्टविटपो गौनवाक्षो दशश्च दीद्विकगोक्यादिवृक्षः त्वमेक एवास्य सतः प्रसूतिस्त्वं सन्निधानं तमनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वान् पश्यन्ति नानानविपश्चितो ये विवर्षि रूपाण्यवबोध आत्मा क्षेमाय लोकस्य चराचरस्य सत्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुः त्वय्यम्बुजाक्षा किल सत्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाद्धिं स्वयं समुत्तीर्य सुदुस्तरं धिमन्महार्णभवार्णवम् भीममदभ्रसौ कृताः भवत्पदाम्बोरुहनावमत्र ते निधाय जाताः
सदनुग्रहो भवान् योन्येरविन्दाक्ष विमुक्तमानिनस्त्वय्यस्त्वभावादविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं परं पदं ततः पतन्तधोनादृतयुष्मदङ्ग्रयः तथा न ते माधव तावका क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानीक च अपमूर्धसु प्रभो विनायकानीकाप मूर्धसु प्रभो सत्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेयमुपाजनं वपुः वेदक्रियायोगतपःसमाधिभिः तवार्हणं येन जनः समीहते सत्वन्न चेताद्धरितं निजं भवेद्विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव सास्य साक्षिणः मनोवचाभ्यामुन्मेजवर्त्मनो देवक्रियायां प्रतियन्तपि यथापि शृण्वन् गृह्णन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयोराविष्टचेता न भवाय कल्पते दिष्ट्या हरेस्याभूतः पदो भुवो भारोपनीतस्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदकैः सुशोभनैः द्रक्ष्यामगां द्यां च तवानुकम्पितान् न ते भवस्येष भवस्य कारणम् विना विनोदं बत तर्कयामहे भवो निरोधस्थितिरप्यविद्यया कृता यतस्त्वय्यभयाश्रयात्मनि मत्स्याश्वकच्छप नृसिंह वराह हंसराजन्यविप्रविबुधेषु कृतावतारः त्वं पासिनस्त्रिभुवनं च यथाधुनेश भारं भुवो हरयदूत्तमनन्दनं ते दिष्ट्याम्यते कुक्षिगतः परः पुमानं शेन साक्षात् भगवान् भवाय नः माभूद्भयं भोजपतेर्मुमुर्षोर्गोप्ता यदूनां भविता तवात्मजः श्रीशुक उवाच इत्यभिष्टूय पुरुषम् यद्रूपमनिदं यथा ब्रह्मेशानोपरोधाय देवाः प्रतियुर्दिवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गर्भगत विष्णोः ब्रह्मादिकृत स्तुतिर्नाम द्वितीयोऽध्यायः।